जय श्री कृष्ण। वसुदेव सुतं देवं कंसचानूलमादनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरा गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री परमात्मने नमः। श्रीमद् भगवद् गीता अथ नवमो अध्यायः। श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्या मनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षामगमं धर्म्यं सुसुखं कर्तुमवयम् अश्चिधानपुरुषा धर्मस्यास्य परन्तप अप्राप्यमाने वर्तन्ते मृत्यु संसार वर्तमने मया तदमिदंसर्वै जगदव्यक्तमूर्तिना मतस्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मास्थानि भूतानि पश्य मे योगमेश्वरम् भूतभ्रन्न च भूतस्तु ममात्मा भूतभावनः यथाकाशस्थितो नित्यवायुः सर्वत्र गोमः तथा सर्वाणि भूतानि मत्स्यानि इत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं याति मामिकां कल्पक्षये पुनस्थानि कल्पादौ विसृजाम्यहं प्रकृतिं सामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमां कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निभन्नन्ति धनञ्जय उदासीनवदासीनमसक्तन्तिषु कर्मसु मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं फलं भावमजानन्तो मम भूतमहेश्वरम् मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसी मासुरीं चैव प्रकृतिमोहिनीं श्रिता महात्मानस्तु मां पाथो देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमवयम् सततं कीर्तयन्तो मां यदं दशदुनव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञस्मरामहौषधं मन्त्रोऽहमहमेव वज्रम् अहं यज्ञरहुतं पितामस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओंकार लुक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुवेत् प्रभवः प्रस्थानं निधानं बीजमव्यम् तपाम्यहमहं वर्षन् निघृह्णान्त्यसुजामि च अमृतं चैव मृत्युश्च सदसज्जाहमर्जुन दैविद्या मां सोम पाकभूत पापा यज्ञैर्दृष्ट्वा स्वर्गतिं पाठयन्ते ते पुण्यमा साधुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीरे पुण्ये मत्यलोकं विशन्ति मायाधरे जन्मनोप्यपन्नागतागतगामकामा लभन्ते अननाशिन्तयन्तो मां ये जनाक्वर्युपासते तेषां नित्याभियुक्तानां व्योमक्षेमं वहाम्यहम् ये पन्य देवता भक्ता यजन्ति श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां मोक्षा च प्रभुरेव च एतु माम भजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देववता देवान् पितृनान्ति पितृव्रता भूतानि यान्ति भूतेजा यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्ता प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः गरः यत्कलोषि यदश्नासि यज्जुहोऽसि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुलुष्वमडर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि समोऽहं सर्वभूतेषु न मे द्रष्टोऽसि न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्।
अपि चेतुरा चालो भजते मामनन्या बाग साधुरेव समन्तव्य सम्यग् व्यवसितो हि सः शप्रं भवति धर्मात्मा शश्यन् शान्तिं निगच्छति। कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति माम हि पार्थ प्रपाशित्य येऽपि सुपापयो नया सितो वैशा सता शूद्रास्तेऽपि याति पलाङ्गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता लजशयस्तथा अनित्यम् असुखम् लोकम् इमं प्राप्य भजस्व मा मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामेव पश्यसि उक्त्वैव आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्यालाजगुह्यं योगो नाम नमोऽध्यायः। हरये नमः हरये नमः हरये नमः हरये नमः। योगेशं सच्चिदानन्दं वासुदेवं रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। जय श्रीकृष्ण।